अफगानिस्तानस्य राजधान्याः काबुलस्य विमानपत्तने द्वौ विस्फोटौ जातौ। विमानपत्तनस्य विस्फोटस्य पुष्टिः अमेरिकीयरक्षामन्त्रालयेन पेण्टागन् एतेन कृता। विस्फोटेन 13 अमेरिकीयसैन्यकर्मिणः समेत्य 70 अधिकाः जनाः मृताः, सार्धैकशतं जनाश्च हताः। काबुल विमानपत्तन आक्रमणम् अभिलक्ष्य अमेरिकीयः राष्ट्रपतिः उक्तवान् यत् आक्रमणकर्तारः न कदापि क्षमायोग्याः। बाइडेनः उक्तवान् यत् आक्रमणकर्तॄन् प्रति शीघ्रमेव महत्त्वपूर्णः निर्णयः ग्रहीष्यते। फ्रांस् ब्रिटेन देशाभ्याम् अपि विस्फोटस्य कटुशब्दैः निन्दा कृता। देशे राष्ट्रव्यापी सूच्यौषध अभियानस्य अन्तर्गतं साम्प्रतं यावत् 61 कोटितः अधिकेभ्यः जनेभ्यः सूच्यौषधानि प्रदत्तानि। अनेन भारतम् एकां महत्त्वपूर्णाम् उपलब्धिं प्राप्तवत्। कोविड महामार्या केरले स्थितिः चिन्ताम् उत्पादयति। एकस्मिन् एव दिवसे 31,000 नूतनानि प्रकरणानि प्राप्तानि। केन्द्रीय गृहसचिवेन केरल महाराष्ट्रयोः मुख्यसचिवयोः सह महत्त्वपूर्णा मन्त्रणा विहिता। स्वास्थ्यमन्त्रालय अनुसारेण कोविड महामारी विषये सेप्टेम्बर-ऑक्टोबर मासौ महत्त्वपूर्णौ। अपि च क्रीडावार्तासु भारत इंग्लैंडयोः मध्ये क्रीड्यमानायाः तृतीय क्रिकेट निकषस्पर्धायाः द्वितीयदिवसे इंग्लैंडदलं दृढीभूतम्। इंग्लैंडदलेन द्वितीयदिवससमाप्तिं यावत् 23 अधिक 400 धावनाङ्काः समर्जिताः। इंग्लैंडनायकेन शतकीयप्रदर्शनं कृतम्। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। अफगानिस्ताने तालिबान नियन्त्रण अनन्तरं स्थितिः चिन्ताकरी अस्ति। वैश्विकपटले अपि अफगानिस्तान विषये चिन्ता प्रकटिता। गतदिने राजधान्यां काबुले आतङ्क्य आक्रमणस्य सूचना प्राप्ता। राजधान्याः काबुल विमानपत्तने द्वौ विस्फोटौ जातौ। विमानपत्तनविस्फोटस्य पुष्टिः अमेरिकीयरक्षामन्त्रालयेन पेण्टागन् एतेन कृता। एतस्मिन् विस्फोटे न्यूनातिन्यूनं 60 जनाः मारिताः, अनेके जनाश्च हताः। विस्फोटे अमेरिकीयसैन्यकर्मिणः अपि मारिताः। सूचनानुसारेण 13 अमेरिकीयसैन्यकर्मिणः मारिताः। सूत्रानुसारेण काबुल विमानपत्तनस्य प्रवेशद्वारेषु आत्मघातिनौ द्वौ विस्फोटौ जातौ। एतस्मिन् विस्फोटे न कस्यापि भारतीयजनस्य मृत्योः सूचना प्राप्ता। विदेशमन्त्री डॉक्टर जयशंकरः गतदिने नवदिल्ल्यां समनुष्ठिते संसद उपवेशने विभिन्नराजनीतिकदलनेतॄन् अफगानिस्तानस्य वर्तमानस्थितिं संसूचितवान्। सहैव डॉक्टर जयशंकरः अफगानिस्तानदेशात् अधुना यावत् प्रत्यागतानां भारतीयान् उद्दिश्य सममेव भविष्यत्कालिकी भारतस्य रणनीतिविषये अपि राजनीतिकदलान् संसूचितवान्। Most of the Indians, but not all of them. There are still a few out there. Some of them could not make it for the flight yesterday, but definitely we will try and bring out everybody. We have also brought out some Afghan citizens who wanted to come to India at this point of time, like by instituting an e-visa policy. The overall sense was that government is very, very strongly committed to ensuring the full evacuation as soon as possible. उपवेशने राष्ट्रवादी कांग्रेस दल प्रमुखः शरद पवारः, कांग्रेस दलस्य नेता मल्लिकार्जुन खड़गे, अधीररंजन चौधरी, तृणमूल कांग्रेस दलस्य सांसदः सौगत रॉयः, टी.आर. बालू, बीजू जनता दलस्य प्रसन्ना आचार्याः उपस्थिताः आसन्। केन्द्रीय मंत्री प्रहलाद जोशी, पीयूष गोयलः, वी मुरलीधरनः, मीनाक्षी सेखी, अर्जुन राम मेघवालः, विदेश सचिव हर्षवर्धनः, अन्ये वरिष्ठाः सुरक्षाधिकारिणश्च समुपस्थिताः आसन्। देश का मामला है और लोगों के हित में, देश के हित में हम एकजुट होकर काम करना है। भारतं काबुल विमानपत्तन विस्फोटानाम् आलोचनां कृतवत्। भारतीय शासनेन आतंकी आक्रमणे मृतानां परिवारेभ्यः शोकसंवेदनाः प्रकटिताः। भारतीय विदेश मन्त्रालयः उक्तवान्
यत् काबुले जातेन विस्फोटेन एकवारं पुनः आतङ्कवादं प्रति वैश्विकपटले परस्परसहयोग ऐक्यभावनायाः आवश्यकता प्रकटिता। वैश्विकपटले आतङ्कवादं प्रति ऐक्यभावनया पूर्णसहयोगेन च कठोराचरणं भवेत्। काबुल विमानपत्तन आक्रमणम् अभिलक्ष्य अमेरिकीयः राष्ट्रपतिः उक्तवान् यत् आक्रमणकर्तारः न कदापि क्षमायोग्याः। बाइडेनः उक्तवान् यत् आक्रमणकर्तॄन् प्रति शीघ्रमेव महत्त्वपूर्णः निर्णयः ग्रहीष्यते। अस्माकं प्रथमं लक्ष्यम् अस्ति यत् अफगानिस्तानतः अमेरिकीयनागरिकाः संरक्षयेयुः। अफगानिस्तानात् अमेरिकीयनागरिकाणां प्रत्यागमनप्रक्रिया निरन्तरं चालिता भविष्यति। एतस्मिन् अभियाने न कोऽपि विरामः भविष्यति। My heart aches for you. But I know this. We have a continuing obligation, a sacred obligation to all of you, families of those heroes. That obligation is not temporary, it lasts forever. The lives we lost today were lives given in the service of liberty, the service of security, the service of others. In the service of America. To those who carried out this attack, as well as anyone who wishes America harm, know this: we will not forgive. We will not forget. We will hunt you down and make you pay. I will defend our interests and our people with every measure at my command. We will not be deterred by terrorists. We will not let them stop our mission. We will continue the evacuation. I've also ordered my commanders to develop operational plans to strike ISIS-K assets, leadership, and facilities. We will respond with force and precision at our time, at the place we choose, in a moment of our choosing. Here's what you need to know. These ISIS terrorists will not win. We will rescue the Americans in there. We will get our Afghan allies out. And our mission will go on. America will not be intimidated. फ्रांसस्य राष्ट्रपतिः इमैनुअल मैक्रः उक्तवान् यत् काबुले स्थितिः अधिका गभीरा अभवत्। फ्रांसस्य नागरिकाणां प्रत्यागमनप्रक्रियायाः कृते फ्रांस प्रशासनम् अमेरिकीयसहयोगिभ्यः सह समन्वयनं स्थापयति। ब्रिटेनस्य प्रधानमन्त्री बोरिस जॉन्सनः उक्तवान् यत् काबुलस्य हामिद करज़ई विमानपत्तन आक्रमण अनन्तरम् अपि ब्रिटेनस्य नागरिकाणां ततः प्रत्यागमन अभियानं निरन्तरं भविष्यति। लण्डने ब्रिटिश वार्ताहरान् सम्बोधयन् जॉन्सनः उक्तवान् यत् ब्रिटेन प्रशासनेन अधिकतमाः पात्रजनाः अफगानिस्तानात् निष्कासिताः सन्ति। We want to help with the humanitarian crisis, the difficulties that people in Afghanistan, people fleeing Afghanistan are going to experience. But when it comes to engaging with the Taliban and engaging with the government in Afghanistan, whatever its exact composition, the G7 has huge leverage. And today, the G7 agreed, we brought them together, and they agreed a roadmap for future engagement with the Taliban. So that, if those huge funds are going to be unfrozen eventually for use by the government and people of Afghanistan, then what we're saying is Afghanistan can't lurch back into becoming a breeding ground of terror. Afghanistan can't become a narco state. Girls have got to be educated up to the age of 18 and so on. देशे नूतन ड्रोन इति वायवीय निरीक्षण यन्त्रनीतिः अधिसूचिता। सम्प्रति ड्रोन एतस्य नियमेषु परिवर्तनानि अधिसूचितानि। प्रधानमन्त्री नरेन्द्र मोदी एतस्मिन् विषये उक्तवान् यत् ड्रोन इति अस्य नवीय नियमैः स्टार्टअप्स् एतस्य कृते एतस्मिन् क्षेत्रे कार्यरतेभ्यः युवकेभ्यः च बहुलाभः भविष्यति। ट्वीट सन्देशे श्रीमोदी लिखितवान् यत् एतैः नियमैः नवाचारस्य व्यापारस्य च नवीना आशा उदिता। अथ च नवाचारस्य प्रौद्योगिक्याः अभियान्त्रिक्याः च माध्यमेन भारतं ड्रोन हब
इति केन्द्रत्वेन विकासयितुम् अपि सुविधा उपलब्धा भविष्यति। श्रीमोदी उक्तवान् यत् नवीनाः नियमाः अस्य क्षेत्रस्य कृते बहु उपयोगिनः सिद्धाः भविष्यन्ति। प्रधानमन्त्री उक्तवान् यत् एते नियमाः विश्वासे स्वयं सत्यापने च आधारिताः सन्ति। देशे प्रवर्तमानस्य राष्ट्रव्यापी सूच्यौषध अभियानस्य अन्तर्गतं साम्प्रतं यावत् 61 कोटितः अधिकेभ्यः जनेभ्यः सूच्यौषधानि प्रदत्तानि। अनेन भारतम् एकां महत्त्वपूर्णाम् उपलब्धिं प्राप्तवत्। राष्ट्रीय सूच्यौषध अभियानस्य 23-अधिक-200तमे दिवसे 68 लक्षेभ्यः जनेभ्यः सूच्यौषधानि प्रदत्तानि। एतेषु जनेषु 46 लक्षजनेभ्यः सूच्यौषधानां प्रथमा मात्रा, सममेव 21 लक्षेभ्यः जनेभ्यः द्वितीया मात्रा च प्रदत्ता। स्वास्थ्यमन्त्री मनसुख मंडावियाः ट्वीट सन्देशे लिखितवान् यत् भारतेन 50% जनानां सूच्यौषधीकरणेन सह एका महत्त्वपूर्णा उपलब्धिः समधिगता। एतत् ध्यानास्पदम् अस्ति यत् राष्ट्रीय सूच्यौषध अभियानस्य तृतीयचरणे साम्प्रतं यावत् 18-44 वयोवर्गीयेभ्यः 23 कोटितः अधिकेभ्यः जनेभ्यः सूच्यौषधानां प्रथमा मात्रा, सममेव 2 कोटितः अधिकेभ्यः जनेभ्यः द्वितीया मात्रा च प्रदत्ता। कोविड महामार्या केरले स्थितिः चिन्ताम् उत्पादयति। एकस्मिन् एव दिवसे 31,000-अधिकानि नूतनानि प्रकरणानि प्राप्तानि। केन्द्रीय गृहसचिवेन केरल महाराष्ट्रयोः मुख्यसचिवयोः सह महत्त्वपूर्णा मन्त्रणा विहिता। स्वास्थ्यमन्त्रालय अनुसारेण कोविड महामारी विषये सेप्टेम्बर-ऑक्टोबर मासौ महत्त्वपूर्णौ भविष्यतः। राष्ट्रपतिः रामनाथ कोविन्दः उत्तरप्रदेशस्य यात्रायाः द्वितीयदिवसे अद्य लखनऊ नगरे उत्तरप्रदेशस्य पूर्वमुख्यमन्त्रिणः डॉक्टर सम्पूर्णानन्दस्य प्रतिमायाः अनावरणं करिष्यति। सहैव कैप्टन मनोज पाण्डेय सैन्यविद्यालये एकस्य सभागारस्य अपि उद्घाटनं करिष्यति। राष्ट्रपति कोविन्दः लखनऊ नगरे संजय गांधी स्नातकोत्तर आयुर्विज्ञान संस्थानस्य 26तमे दीक्षान्तसमारोहे सम्मिलितः भविष्यति। एतत्पूर्वं राष्ट्रपतिः रामनाथ कोविन्दः लखनऊ स्थितस्य भीमराव अम्बेडकर विश्वविद्यालयस्य 9मे दीक्षान्तसमारोहे भागं गृहीतवान्। अस्मिन् समारोहे 1424 छात्रेभ्यः उपाधयः प्रदत्ताः। नूतनशिक्षानीतेः अन्तर्गतम् उत्तरप्रदेशप्रशासनेन ये नूतनपदक्षेपाः उत्थापिताः तेषां राष्ट्रपतिः स्वसम्बोधने प्रशंसां कृतवान्। तेन उक्तं यत् छात्राः वृत्ति अधिगृहीतानां स्थाने वृत्तिप्रदातारः भवेयुः। सहैव राष्ट्रपतिः बालिकानां प्रदर्शनस्य प्रशंसां कृतवान् तथा च ओलम्पिक क्रीडाकुम्भे तासां प्रदर्शनस्य उल्लेखम् अपि कृतवान्। आज हमारी बेटियां हमारे समाज और देश का गौरव पूरे विश्व में बढ़ा रही हैं। हाल ही में संपन्न हुए ओलंपिक खेलों में हमारी बेटियों के प्रदर्शन से पूरे देश में गर्व की भावना का संचार हुआ है। आज प्रत्येक क्षेत्र में हमारी बेटियों ने अपनी प्रभावशाली उपस्थिति दर्ज की है। समान अवसर मिलने पर प्रायः हमारी बेटियां हमारे बेटों से भी आगे निकल जाती हैं। ऑगस्ट मासस्य 29तमे दिनाङ्के क्रीडा दिवसः अस्ति। एतस्मिन् अवसरे केन्द्रीय क्रीडामन्त्री अनुराग सिंह ठाकुरः फिट इंडिया मोबाइल एप्लिकेशन इति चलदूरभाषसञ्चारतन्त्रीय नूतनायाः व्यवस्थायाः प्रक्षेपणस्य निर्णयः गृहीतः। प्रक्षेपणस्य एषः कार्यक्रमः नवदेहल्याः ध्यानचन्द राष्ट्रीय क्रीडाङ्गणे आयोजयिष्यते। भारत इंग्लैंडयोः मध्ये क्रीड्यमानायाः तृतीय क्रिकेट निकषस्पर्धायाः द्वितीयदिवससमाप्तिं यावत् इंग्लैंड दलं दृढीभूतम्। इंग्लैंड दलेन साम्प्रतं यावत् प्रथमपर्याये 8 क्रीडकहानिपुरस्सरं 23-400 धावनाङ्काः समर्जिताः। इंग्लैंड नायकः जो रूटः शतकीयप्रदर्शनं कृतवान्। समेत्य इंग्लैंड दलं सम्प्रति 45-300 धावनाङ्कैः सह अग्रेसरत्वं भजते। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।